अथैष सल्लोकदया सुधार्द्रया सदागमस्तेन निरासकामया रमावरावास भुवा विशारदो विशालया चिन्तयदात्मनो धिया अनन्यसंगात् गुणसंगिता हरेः जनस्य मानन्तु विशिष्टचेष्टितम् असंगमस्मात् प्रकटीकरोम्यहं निजं भजन् पारमहंस्यमाश्रमम् मम प्रभोर्नापरथा हि शोभते द्विषत्सु विष्णुं यददण्डधारणम् हरिस्वसानन्वचिरादसद्भिदे भवेदतो नास्मि च दण्डधारकः विचिन्तयन्नित्थमनन्तचिन्तकः समस्तसन्न्यासनिबद्धनिश्चयः असावनुज्ञार्थमथानमद्धरिं समस्तसंव्यापिनमात्मदायकम् निजे जने किं नमसीति पृच्छति ब्रुवन् स्ववस्तु प्रणतिं व्यधामिति गुरोः किलान्वेषणवान् जगद्गुरुः तदा जगामाखिललोकशिक्षकः यतिर्यतात्मा भुवि कश्चनाभवत् विभूषणो भूरिविरक्तिभूषणः न नाममात्राच्छुचिमर्थतोऽपि यं जनोच्युतप्रेक्ष्यमुदाहरत् स्फुटम् पुरैष कृष्णाकरसिद्धशुद्धिमद्वरान्न भुक्त्याखिल पाण्डवालये विशोधितात्मा मधुकृत् प्रवृत्तिमान् चचार कांश्चित् परिवत्सरान् मुदा अभूत्कुशास्त्राभ्यसनं न पातकं क्रमागतात् विप्रतिसारतो यतेः यथा कुशस्त्राध्यसनं मुरद्विषः पदाम्बुजे व्याधवरस्य गर्हितम् विनीतमाम्नाय शिरो विशारदं सदैव तत्त्वं प्रबुभुत्सु मादरात् गुरुर्विदित्वोपगतां निजामृतिं कदाचिदूचे तमुपह्वरे गिरम् अहं स्वयं ब्रह्म न किञ्चिदस्ति मत् परं विजृम्भेत यदा स्फुटं चितिः इतीह माया समयोपपादितं निरन्वयं सुवृतमास्म विश्वसीः यदेतदात्मैक्यमुपास्ति चोदितं न मे गुरोरप्यपरोक्षतां गतम् पुरातनानामपि सौम्य कुत्रचित् ततो मुकुन्दं भज संविदे मुदा इतीदमादिश्य वचो वचस्विनी स्वके गुरौ लोकमथान्यमीयुषी असेवतालोच्य मुहुर्गुरोर्गिरं सरोप्य पीठालयमिन्दिरावरम् सुभक्तिना तेन स भक्तवत्सलो निषेवितस्तत्र परं बुभुत्सुना भविष्यतः शिष्यवराद्धि माम् इति प्रविष्टः पुरुषं तमभ्यधात् प्रतीक्षमाणं तमनुग्रहं मुदा निषेवमाणं पुनरम्बुजेक्षणम् सतां गुरुः कारणमानुषाकृतिः यतिं प्रशान्तं तमुपाससादसः सुतं यतीन्द्रानुचरं विरागिणं निशम्य सन्न्यासनिबद्धमानसम् सुवत्सलौ रूप्यतलालयस्थितं वियोगकान्तौ पितरौ समीयतुः वराश्रमस्ते जरतोरनाथयोः न जीवतो स्यादगिनन्दनावयोः सयाचनं वाक्यमुदीर्यताविदं परीत्य पुत्राय नतिं वितेनतुः नतिर्न शुश्रूषु जनाय शस्यते न तं भवद्भ्यां स्फुटमत्र साम्प्रतम् अहो विधात्रा स्वयमेव दापिता तदभ्यनुज्ञेति जगाद स प्रभुः अनुत्तरज्ञः सतमर्थयन् पुनः यतीन्द्रमानं यगतः प्रियायुतः
गृहे वसन् कल्पसमाङ्क्षणान्नयन् सुताननेन्दोरनिशं ततो स्मरत् सचिन्तयन् पुत्रमनोरथं शुचा पुनश्च तीर्थोपगतो महानदीम् यतीश्वरानुवृतमात्मनन्दनं तमैक्षत ग्रामवरे मठान्तरे सजातकोपाकुलितो धरासुरो महात्मनां लङ्घनभीरुरप्यलम् सुतस्य कौपीनधृतौ हि साहस प्रतिश्रवो मे दृढ इत्यभाषत क्षणेन कौपीनधरो निजं पटं विदार्य हेतात कुरुष्व साहसम् इति ममुक्त्वा प्रभुरब्रवीत् पुनः शुभान्तरायं न भवांश्चरेदिति न पुत्रपित्रोरवनं विना शुभं वदन्ति सन्तो ननु तौ सुतौ मृतौ निवर्तमाने न हि पालकोऽस्तिनौ त्वयीति वक्तारममुं सुतो ब्रवीत् यदा विरक्तः पुरुषः प्रजायते तदैव सन्न्यासविधिः श्रुतौ श्रुतः न सङ्गहीनोऽपि परिव्रजामि वाम् अहं तु शुश्रूषुमकल्पयन्निति बहुश्रुतत्वाद्यदि तत्सहे बलात् न सा सवित्री विरहं सहेतते इति द्विजेनाभिहितेन मत्सतं भवाननुज्ञां प्रददात्विति ब्रुवन् विचिन्त्य विद्वान् स निरुत्तरीकृतः तथास्तु मातानुवदेद्यतीति तम् उदीर्य कृच्छ्रादुपगम्य मन्दिरं प्रिया सकाशे तमुदन्तमब्रवीत् निशाचरारेरिव लक्ष्मणः पुरा वृकोदरस्येव सुरेन्द्रनन्दनः गदोऽथ शौरेरिव कर्मकृत्प्रियः सुभक्तिमान् विश्वविदोऽनुजोऽभवत् कदाचिदाप्यालय बुद्धिरालयं निवेदयन् पालकमेनमेतयोः दृढस्व सन्न्यासनिषेधनिश्चयां धवानुमत्येदमुवाच मातरम् वराश्रमाप्तिं मम संवदस्व मां कदाचिदप्यम्ब यदीच्छसीक्षितुम् यदन्यथा देशमिमं परित्यजन् न जातु दृष्टेर्विषयो भवामि वः इति ब्रुवाणे तनये कदाचिदप्यदर्शनं तस्य मृतेर्निदर्शनम् विचिन्त्य पर्याकुलिता चिकीर्षितं सुतस्य कृच्छ्रान्यरुणन्न सा शुभा अथोपगम्यैष गुरुं जगद्गुरुः प्रसाद्य तं देववरप्रसादितः सदा समस्ताश्रमभाक्सुरेश्वरो विशेषतः खल्वभजद्वराश्रमम् क्रियाकलापं सकलं सकालवित् विधानमार्गेण विधाय केवलम् सदा प्रसन्नस्य हरेः प्रसक्तये मुहुः समस्तं व्यसनं समभ्यधात् अनन्तमात्रान्तमुदाहरन्ति यं त्रिमात्रपूर्वं प्रणवोच्चयं बुधाः तदा भवद्भावि चतुर्मुखाकृतिः जपाधिकारी यतिरस्य सूचितः गुणानुरूपोन्नतिपूर्णबोध इत्यमुष्य नाम द्विजवृन्दवन्दितः उदाहरद्भूरि यशाहि केवलं न मन्त्रवर्णः स च मन्त्रवर्णकः निरङ्गरागं मुखरागवर्जितं विभूषणं विष्टपभूषणायितम् अमुं धृताषाढमवेक्ष्य मेनिरे स्वभावशोभानुपमेति जन्तवः भुजङ्गभूतेश विहङ्गपादिकैः प्रवन्दितः सावसरप्रतीक्षणैः न नाम सोऽयं गुरुपूर्वकान्यतीन् अहो महीयो महतां विडम्बनम्
वराश्रमाचार विशेष शिक्षणं विधित्सुरस्याचरितं निशामयन् विशेष शिक्षां स्वयमाप्यधीरधीः यतीश्वरो विस्मयमायतान्तरम् सरोप्य पीठालयवासिने यदा ननामनाथाय महामतिर्मुदा तदा मुनाग्राहि नरप्रवेशिना भुजे भुजेनाशु भुजङ्गशायिना चिरात्सु तत्त्वं प्रबुभुत्सुना त्वया निषेवणं मे यदकारि तत्फलम् इमं ददामीत्यभिधाय सोमुना तदा प्रणीय प्रददेच्युतात्मने अनुग्रहन्तं प्रतिगृह्य सादरं मुदात्मनाप्तां कृतकृत्यतां स्मरन् अभूदसङ्गोऽपि न तत्सु सङ्गवान् असङ्गभूषा ननु साधु संगिता या सति स्वस्तटिनी मुहुर्मुहुः नमत्यनुज्ञार्थिनि भूरि चेतसि तमस्मरत्स्वामिनमेव दोनधीः गुरुर्भविष्यद्विरहाग्निशङ्कया इतस्तृतीये दिवसे द्युनिम्नगा त्वदर्थमास्माकतटाकमावृजेत् अतो नयाया इति तं तदा वदत् प्रविश्य कञ्चित् करुणाकरो हरिः तदाज्ञयोपागत जाह्नवी जले जनोऽत्र सस्नौ सह पूर्णबुद्धिना ततः परं 12 वत्सरान्तरे सदा व्रजेत् सा तदनुग्रहाङ्किनी गते दिनानां दशके समासके वराश्रमं प्राप्य सपत्रलम्बनम् जिगाय जैत्रान् बहुतर्ककर्कशान् स वासुदेवाह्वय पण्डितादिकान् गुरोस्वशिष्यं चतुरं चिकीर्षतः प्रचोदनात् श्रोतुमिहोपचक्रमे अथेष्टसिद्धिश्चलजातिवारिधिः निरादरेणापि महात्मना मुना तदाद्यपद्यस्थमवद्यमण्डलं यदा वदत् षोडशकद्वयात्मकम् उपर्यपास्तं तदिति ब्रुवत्यसौ गुरौ तमूचे प्रणिगद्यतामिति भवत्प्रवक्तृत्वसमर्थता न मे सकोपमित्थं ब्रुवतिव्रतीश्वरे अपीह माया समये पटौ नृणां बभूव तद्दूषण संशयां पुरः बुधोभिधानं श्रवणं बुधेतरो ध्रुवं विदध्याद्विमुमुक्षुरात्मनः यतिर्विशेषादिति लोकचोदनात् प्रवक्ति माया समयं स्म पूर्णधीः अखण्डितोपन्यसनं विसंशयं ससम्प्रदायं प्रवचो दृढोत्तरम् समागमन् श्रोतुममुष्य साग्रहाः जनाश्रुताढ्याश्चतुरा बुभूषवः गुणोरुपान्ते श्रवणे रतैर्द्विजैः सपञ्चशैर्भागवते कदाचन बहुप्रकारे लिखिते तु वाचिते प्रकारमेकं प्रभुरभ्यधादृढम् परप्रकारेष्वपि सम्भवत्सुते विनिर्णयोऽस्मिन् कथमित्युदीरिते मुकुन्दबोधेन महाहृदब्रवीत् प्रकारमेकं भगवत्कृतं स्फुटम् निगद्यतां गद्यमिहैव पञ्चमे जगद्गुरोर्वेत्थ कृतिस्थितिं यदि इति ब्रुवाणे यति सत्तमे स्वयं तदुक्तमार्गेण जगाद भूरिहृत् अशेषशिष्यैश्च तदाज्ञया तदा परीक्षणायैक्षि समस्तपुस्तकम् स तत्र हन्तैकतमे स्थितं त्यजन् न तावदध्यायनिकायमभ्यधात् अत्र जन्मनि न यत् पठितं ते
चैत्रभाति कथमित्यमुनोक्ते पूर्वजन्मसु हि वेदपुरेदं सर्वमित्यमितबुद्धिरुवाच इति बहुविध विश्वाश्चर्यचित्तप्रवृत्तेः जगति वितति मायन्नूतनाप्यस्य कीर्तिः क्षपितततमस्का भास्करीव प्रभालम् सुजनकुमुदवृन्दानन्ददा चन्द्रिकेव इति श्रीमत्कविकुलतिलकत्रिविक्रमपण्डिताचार्यश्रुत श्रीनारायणपण्डिताचार्य विरचिते श्रीसुमध्वविजये महाकाव्ये आनन्दाङ्के चतुर्थः सर्गः।